अङ्गम् हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गलेवमुलाभरणम् तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियम् दिशतु सागरसम्भवाया आ मीलिताक्षमधिगम्य मुदा मुकुन्दम् नन्दकन्दमनिमेषमानङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्ये भवे मम भुजङ्गशयाङ्गनायाः हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाना कल्याणमावहतु मे कमलालया कालाम् मुदालि ललितो रसिकैटारे धाराधने स्फुरति या तडिदङ्गनेव मातुः जगता महनीय मूर्तिः भद्राणि दिशतु भागवनन्दनायाः प्राप्तम् पदम् प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत् तदिहमन्थरमीक्षणार्थम् मन्दालसं चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकम् रविद्विषोऽपि एषम् निशीलतोमीक्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयाद्रदृष्ट्या त्रिविष्टपपदम् सुलभम् लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टा पुष्टिम् मम पुष्करविष्टरायाः दद्यादयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशो विषण् दद्याद्दयानुपवनो स्मिल् न किञ्चन विहङ्गशिशौ विषण् दुष्कर्म घर्ममपनीयचिराय दूरम् नारायण ना ना प्रणयिनी नय ना नाम गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखर स्थितिप्रलय केलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफल प्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणादमायि शत्यै नमोऽस्तु शतपत्र निकेतनाय पुष्टि नमोऽस्तु पुरुषोत्तमवल्लभाये नमोस्तु नालीकनिवाननाय नमोऽस्तु नमोस्तु नाली नमोऽस्तु सोमामृतसोदराय नमोऽस्तु वल्लभाय नमोऽस्तु हे नमोऽस्तु भूमण्डल नायिकायै नमोस्तु, नमोस्तु देवादिदयापराय नमोस्तु शार्लायु लवल्लभायै नमोऽस्तु देवी भृगुनन्दनाय नमोऽस्तु विष्णारुरसिष्ठिता कमलेक्षणी नमास्तु बुद्धि भुवन प्रसूत्ये नमोऽस्तु देवादिभिरचितायै नमोऽस्तु नन्दात्मज वल्लभाये सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोभाक्षी त्वद्वन्दनानि धरणोद्यतानि मामेव मातरैशङ्करयतु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वाम् मुरारि हृदयेश्वरी भजे सरसिजनिलये सरोजहस्ते धावळतमाम् सुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनाज्ञे त्रिभुवन करि प्रसीद मह्यम् भगवती हैवल्लभे मान्ये त्रिभुवन करि प्रसीद मह्यम् दिग्धस्तिभिक् कनक कुम्भमुखावसृष्टर्वा चारु जल जलक्लुताङ्गी प्रातर्नमामि जगताम् जननी अशेषलोकाधिना छृहिणीम् अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणा पूरतरङ्गितैरपानि अकिञ्चनाना प्रथमम् पात्रम् अकृत्रिमम् दयायाः सुवर्ति य सुरमुरवदम् त्रयी त्रिभुवनमातरं रमा गुणा